इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी संसदः प्राविट् सत्रं देशस्य सामूहिकोपलब्धीनां वास्तविकोत्सवः इति ब्रुवन् ऑपरेशन सिन्दूरेति काले पूर्णविश्वेन भारतस्य सैन्यशक्तिः दृष्टा इत्यपि उक्तवान्। केन्द्रीयप्रशासनेन प्रतिपादितं यत् AI-177 विमानदुर्घटनायाः अन्वेषणं AAIB इत्यनेन पारदर्शकतया क्रियते। ढाकानगरे बांग्लादेश वायुसेनायाः विमानं मेल्टोन् महाविद्यालये अपतत्। न्यूनातिन्यूनं 19 जनाश्च मृताः। ऋतुविज्ञानविभागेन अद्य जम्मूकश्मीर हिमाचलप्रदेशयोः वर्षायै रेड अलर्ट इति दक्षिण ओडिशा झारखण्ड छत्तीसगढ़ राज्येभ्यश्च ऑरेंज अलर्ट इति सञ्चेतना प्रदत्ता। अपि च अद्य कैरोनगरे आरब्धे विश्व कनिष्ठ स्क्वैश चैम्पियनशिप इति क्रीडायां स्क्वैश क्रीडायाः किशोरक्रीडकः अनाहत सिंहः भारतीयदलस्य नेतृत्वं करोति। अथ वार्ताः विस्तरेण। अद्य संसदः प्राविट् सत्रस्य आरम्भः अभवत्। प्रधानमन्त्रिणा नरेन्द्र मोदिना आशा प्रकटिता यत् सत्रमिदं सफलं चर्चाभिश्च समृद्धमपि भवेदिति, येन देशस्य लोकतन्त्रं सुदृढं भविष्यति। अद्य प्रातः संसदः बहिः सत्रारम्भात् प्राक् प्रसारमाध्यमान् सम्बोधयन् प्रधानमन्त्री अवदत् यत् सत्रमिदं राष्ट्राय गौरवाभिवर्धकमस्तीति। ये मानसून सत्र राष्ट्र के लिए एक अपने आप में विजयोत्सव का रूप है, और जब मैं कहता हूं कि ये सत्र राष्ट्र गौरव और विजयोत्सव का सत्र है, तो सबसे पहले तो मैं पहली बार इंटरनेशनल स्पेस स्टेशन पर भारत का तिरंगा झंडा वहां लहराना, यह हर देशवासी के लिए गौरव की पल है। प्रधानमन्त्री अवदत् यत् सम्पूर्ण विश्वेन भारतस्य सैन्यशक्तेः क्षमता दृष्टा। सः अवदत् यत् ऑपरेशन सिन्दूर इति काले भारतीय सैनिकाः 100% सफलतया स्वलक्ष्यं प्राप्तवन्तः। आतंकवादस्य सूत्रधाराश्च तेषां गुप्तस्थानेष्वेव ध्वंसत्वम् अलभन्। इस सत्र के दरमियान भारत की सैन्य शक्ति को बल मिलेगा, प्रोत्साहन मिलेगा, देशवासियों को प्रेरणा मिलेगी, और सैन्य क्षेत्र में जो रिसर्च, इनोवेशन और मैन्युफैक्चरिंग हो रहे हैं, मेड इन इंडिया डिफेंस इक्विपमेंट बन रहे हैं, उसको भी एक बल मिलेगा। प्रधानमन्त्री अवदत् यत् दलस्तरादुपरि उत्थाय प्राधान्येन राष्ट्रहिताय अधिकांश राजनैतिकदलानां प्रतिनिधयः विभिन्नानां देशानां भ्रमणम् अकुर्वन् अन्ताराष्ट्रिय मञ्चे पाकिस्तानस्य भूमिकाञ्च उद्घाटयितुं सामूहिकरूपेण अत्यन्तप्रभावशालिनः अभियानस्य नेतृत्वम् अकुर्वन्निति। प्रधानमन्त्रिणा अग्रे प्रोक्तं यत् भारते आतंकवादस्य, नक्सलमतस्य वा अनेके हिंसात्मक समाह्वानानि जातानि, परन्तु अद्य नक्सलमतस्य, माओमतस्य च प्रभावः द्रुतगत्या संकुचितः भवन्नस्ति। सः अवदत् यत् अतीतस्य रक्तमार्गः अधुना वृद्धेः विकासस्य च हरितक्षेत्रेषु परिवर्तते। अद्य भारतं द्रुतगत्या अग्रे गमिष्यति इत्यपि सः अवदत्। जब 2014 में आप सबने हमें जिम्मेवारी दी, देश फ्रेजाइल 5 की अवस्था से गुजर रहा था। 2014 के पहले वैश्विक अर्थव्यवस्था में हम 10वें नंबर पर थे, और आज भारत तेज गति से दुनिया की तीसरे नंबर की अर्थव्यवस्था बनने की दिशा में आगे बढ़ रहा है, दरवाजे पर दस्तक दे रहा है। सम्पूर्ण राष्ट्रे वर्तमानकाले ऋतोः स्थितिः अनुकूलतया प्रगतिं कुर्वन्ती अस्ति, येन कृषिकार्यार्थं लाभप्रदं पूर्वानुमानं प्राप्यते इति प्रकाशयन् प्रधानमन्त्री अवदत् यत् वर्षाकालः नवान्वेषणस्य, नवीकरणस्य च प्रतीकः अस्तीति। केन्द्रीय नागरिक विमानयान मन्त्री के राममोहन नायडुः अवदत् यत् विमान दुर्घटना अन्वेषण विभागः AAIB इत्यन्वेषणसङ्घः AI-171 इति विमानदुर्घटनायाः अन्वेषणं पारदर्शकतया कुर्वन् अस्ति। श्रीनायडुः अवदत् यत् प्रासंगिक अन्ताराष्ट्रिय विशेषज्ञानां हितधारकाणां च सहभागित्वेन अन्ताराष्ट्रिय मानदण्डानुसारम् एषा प्रक्रिया कठोरतया सम्पाद्यते इति।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। बांग्लादेशस्य ढाकानगरे बांग्लादेश वायुसेनायाः प्रशिक्षणविमानं मेलस्टोन महाविद्यालयस्य परिसरे अपतत्। विमानस्य चालकसहितं न्यूनातिन्यूनं 19 जनाः मृताः। ढाका नगरस्थेन अस्मद्वार्ताहरेण निगदितं यत् बांग्लादेश वायुसेनायाः F-7 इति विमानम् अपराह्ने प्रायः 1:30 महाविद्यालयस्य भवने पतितमिति। अद्य संसदसदस्याः लोकसभायाः अध्यक्षाय ओम बिरला इत्यस्मै न्यायाधीशं यशवन्त वर्मा इत्येनं निष्कासयितुं प्रपत्रमेकं दत्तवन्तः। न्यायमूर्ति वर्मा इत्यमुं विरुध्य महाभियोगप्रस्तावे आहत्य 55 सार्धैकसदस्यैः हस्ताक्षरिताः। बीजेपीति दलसदस्या कंगना रनौत इत्येषा विपक्षस्य निन्दां कुर्वन्ती उक्तवती यत् विपक्षिणः अराजकत्वं जनयन्ति यतोहि ते संसद्कार्यं नेच्छन्तीति। संसदः बहिः प्रसारमाध्यमैः सह वार्तालापं कुर्वन्ती सा उक्तवती यत् विपक्षः सभायाः गौरवं न धारयति। संसदः सञ्चालनाय यत् धनं व्ययते तत् व्यर्थं भवतीति। लोकसभायां विपक्षस्य नेता राहुल गान्धी च संसदः बहिः सम्भाष्य आरोपितवान् यत् सर्वकारेण विपक्षस्य सदस्याः सभायां वक्तुं नानुमिताः, केवलं मन्त्रिणः एव सभायां वक्तुं अनुमताः इति। हाउस में डिफेंस मिनिस्टर को बोलने देते हैं, उनके लोगों को बोलने देते हैं, मगर अगर विपक्ष का कोई कुछ कहना चाहता है तो अलाउड नहीं है। मैं लीडर ऑफ अपोजिशन हूँ, मेरा हक है, तो मुझे तो कभी बोलने ही नहीं देते हैं। तो ये नया अप्रोच है। मगर इशू ये है कि कन्वेंशन कहता है कि अगर सरकार के लोग कुछ बोलें तो हमें भी स्पेस मिलनी चाहिए। राज्यसभायाः सभापतिः जगदीप धनखडः अद्य संसदः उच्चसदनस्य निर्वाचितसदस्यद्वयेन सह नामाङ्कितसदस्यानाञ्च शपथवचनं कारितवान्। एजेपी दलस्य वीरेन्द्रप्रसाद वैश्यः, आसाम बीजेपीति दलस्य कणादपुरकायस्थश्च 2 निर्वाचितौ सदस्यौ स्तः। नामाङ्किताः सदस्याः डॉक्टर मीनाक्षी जैन, सी सदानंदन मास्टर, हर्षवर्धन श्रृंगला च सन्ति। राज्यसभायाः 7 पूर्वसदस्येभ्योऽपि श्रद्धाञ्जलिः प्रदत्ता, ये सद्यः एव दिवङ्गताः। अद्य बिहार विधानसभायाः प्राविटसत्रारम्भः अभवत्। राज्यस्य 17 विधानसभायाः अन्तिमः सत्रः लघुः भविष्यति, यत्र जुलाई मासस्य 25 दिनाङ्कपर्यन्तम् उभयसदनयोः आहत्य 5 उपवेशनानि भविष्यन्ति। अध्यक्षः नन्दकिशोर यादवः अवदत् यत् निर्वाचने जनानां विश्वासः सर्वोपरि भवति, अपि च सः सर्वान् सदस्यान् बिहारराज्ये आगामिनि विधानसभानिर्वाचनानि आयोजयितुं साहाय्यं कर्तुं प्रार्थयत्। बॉम्बे उच्चन्यायालयेन अद्य 2006 मुम्बई रेल विस्फोटन प्रकरणे निर्णायकसाक्ष्याभावात् 12 जनाः दोषमुक्ताः कृताः। न्यायमूर्ति अनिल किशोर श्यामचाण्डक इत्येतयोः विशेषपीठेन अभियोजनपक्षः अभियुक्तेन अपराधं कृतमिति साधयितुं पूर्णतया असफलः अभवत् इत्युक्त्वा 5 मृत्युदण्डात् 7 आजीवन कारावासदण्डात् मोचिताः। सम्बन्धितेऽस्मिन् प्रकरणे विस्फोटेषु 80,100तोऽधिकाः जनाः मृताः आसन्। भारतीय ऋतुविज्ञान विभागेन अद्य जम्मू हिमाचलप्रदेशयोः अत्यधिकवर्षायै रेड अलर्ट इति रक्तसञ्चेतना घोषितास्ति। दक्षिण ओडिशा राज्ये, झारखंड राज्ये, छत्तीसगढ़ राज्ये च प्रचण्डवृष्टेः सम्भावनामनुमीय ऋतुविज्ञान विभागेन नारंगवर्णीय सूचना दत्तास्ति। आकाशवाण्या सह वार्तालापं कुर्वन् ऋतुविज्ञान विभागस्य वरिष्ठः वैज्ञानिकः आर.के. जेनामणिः अवदत् यत् अद्य उत्तर तमिलनाडुप्रदेशे, आन्ध्रप्रदेशे, तेलंगानाप्रदेशे च प्रचण्डवृष्ट्यै नारंगवर्णीया सञ्चेतना दत्तास्ति। अन्ते क्रीडावार्तायां कैरो नगरस्य ब्लैक बॉल स्पोर्टिंग क्लब इत्यत्र आरब्धायां विश्व कनिष्ठ स्क्वैश चैंपियनशिप इति क्रीडायां भारतीयदलस्य नेतृत्वं किशोरवयस्क स्क्वैश क्रीडातारकभूतः अनाहत सिंहः करोति। प्रतिस्पर्धा चेयं शनिवासरं यावत् प्रचलिष्यति इति वार्ताः।